दर्शनं देवदेवस्य दर्शनं पापनाशनं दर्शनं स्वर्गसोपानम् दर्शनं मोक्षसाधनम् दर्शनेन जिनेन्द्राणां साधूनां वन्दनेन च न चिरं तिष्ठति पापम् छिद्रहस्ते यथोदकम् ीतरागमुखम् दृष्ट्वा पद्मराग समप्रवम् नैकजन्म पापम् दर्शनेन विनश्यति दर्शनं जिनसूर्यस्य संसारध्वान्तनाशनम् बोधनं चित्तपद्मस्य समस्तार्थप्रकाशनम् समस्तार्थ प्रकाशनम् दर्शनं जिन सद्धर्मामृतवर्षणम् जन्मदाहविनाशाय वर्धनं सुखवारिरे जीवादितत्त्वप्रतिदर्शकाय सम्यक्त्वमुख्याश्च गुणाश्रयाय प्रशान्तरूपाय दिगम्बराय देवादिदेवाय नमोजिनाय परमात्मप्रकाशाय नित्यं शुद्धात्मने नमः अनन्तानन्तसंसारा